गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ते मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो
विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो
यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो
विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं
गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो
विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो
यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्ड एकदन्ते त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो
विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विक्टो विघ्नराजकः धूमवर्णो भालचन्द्रो दशमस्तु विनायक गणपतिरस्ति मुखोददिशो
यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं गणपूजो वक्रतुण्डः एकदन्तः त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिरस्ति मुखोददिशो यजेन्द्रणं